चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलयस्मिन् सान्निध्यं कुरु। गंगा कुरुदाक्षेत्रे गंगा कलेशनाशिनी त्रिलोकी विजये गंगे हर गंगे नमोस्तुते। पुष्पं प्रक्षेपः ॐ औषधिः प्रतिमो दग्धं पुष्पवतीः प्रसुवरीः अश्वा इव सरिद्वीरुदः पारविष्णवः। ॐ काण्डात् काण्डात् परोहन्ति परुकः परुखस्परि एवाणो दुर्वे तदनु सहस्रेण शतेन च। ॐ यत्पुरुषेणामिघा देवायुभ्यमदन्वद वसन्तो स्यासीलायं मेघमात्मः शरद्धभिः। ताम्बूलं समर्पयामि, द्रव्यदक्षिणां समर्पयामि, प्रार्थयामि। हरिः ॐ दत्वायामि ब्रह्मणा बन्धमानदाशास्ति जजमानो हविर्भिः अहीरमाणो वरुणेह बोधर्जगुं समान आयुः प्रमोक्षिः। ॐ अस्मिन् कलशे साङ्घं सापरिवारं सायुधं सशक्तिकं वरुणम् आवाहयामि, स्थापयामि, पूजयामि। ॐ अपां पदते वं वरुणाय नमः। ॐ कर्मपात्राय नमः। पादयोपाद्यं हस्त्योरर्घ्यं मुखे आत्मनीयं सर्वाङ्गे सुस्नानीयं समर्पयामि। वस्त्रोपवस्त्रं समर्पयामि। ॐ सुजातो ज्योतिः सह शर्म वरोधवा सतस्वा वासो अग्नि विश्वरूपगुं संपयस्व विभावसो। वस्त्रं समर्पयामि, गन्धं समर्पयामि। ऋग्वेदाय नमः, यजुर्वेदाय नमः, सामवेदाय नमः, अथर्ववेदाय नमः। गन्धं समर्पयामि, अक्षतान् पुष्पाणि समर्पयामि, नैवेद्यं नवेदयामि, प्रार्थयामि। ॐ पाशुपाणि नमस्तुभ्यं पद्मणि जीवनायक यावत् प्रदानकर्मस्य तावत्त्वं सन्निधो भव। ॐ अपां वदति वं वरुणाय नमः। ॐ अपवित्रा पवित्रो वा सर्वावस्थां गतो विवाह या सुनीत पुण्डरीकाक्षं सवाझाव्यन्तरा शुचिः। पुण्डरीकाक्षा पुनातो, पुण्डरीकाक्षा पुनातो। आचम्य ॐ गंगा विष्णु विष्णवे नमः। आतं शोधयामि, गंगा विष्णु विष्णवे नमः। मनसा शोधयामि, गंगा विष्णु विष्णवे नमः। सर्वांग शोधयामि। ॐ केशवाय नमः, माधवाय नमः, नारायणाय नमः। अस्तो प्रक्षादयो षण्णो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः। हस्तो प्रक्षालय। अङ्गन्यासः। ॐ वाङ्गमे असि अस्तु, नसोर्मे प्राणोऽस्तु, अक्षुरोर्मे चक्षुरस्तु, कर्ण्योर्मे श्रोत्रमस्तु, बाहोर्मे फलमस्तु, ऊर्ध्वो मे ओजयस्तु, अरिष्ठाणि मे अङ्गानि तनुस्तन्वा मे सहसन्तु। हस्तराय फट। पुनः प्रक्षालय। श्रीकृष्णपरमात्मने नमः। तदात्ममन्त्रनाथाय गन्धः। ॐ गन्धद्वारं दुरादर्शां नित्यपुष्टां गरिष्ठमीम् ईश्वरीं सर्वभूतानां तामेवोपभजे श्रियम्। आत्ममन्त्रनाथाय गन्धः। ॐ अक्षण्णमेव दन्तः प्रियाय दुर्घटस्तोक्तवान् भूमिकानविष्ठयामति यो यान् विन्द्रते हरिः अक्षरान् समर्पयामि। तदाह सूर्य अर्घ्यदानम्। ॐ हि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकम्पयमा भक्त्या घ्राण अर्घ्यं दिवाकर। ॐ गृणि सूर्याय नमः। इदम् अर्घ्यं समर्पयामि। प्रार्थनापूर्वकं नमस्करोमि। ॐ कृष्णेन रजसा वर्तमानो निवेशयन्नमृतं नृत्यं च हिरण्यजेन सविता रथेन देवो जाति भुवनानि पश्यन्। गृहसूर्याय नमः। ज्योतिपूजनम्। ॐ घृतवर्तिकायै नमः। ज्वालामालिन्यै नमः। पादयो पाद्यं हस्तयोरर्घ्यं मुखे आत्मनीयं सर्वाङ्गे सुस्नानीयं समर्पयामि। एष गन्धाय वीक्षिताः इमानि पुष्पाणि समर्पयामि। नैवेद्यं नवेदयामि प्रार्थयामि। ॐ सौख्यं भवतु कल्याणम् आरोग्यं धनसम्पदा मम बुद्धिर्प्रकाशाय दीपज्योतिर्नमोऽस्तु ते। ॐ घृतवर्तिकायै नमः। धूपपूजनम्। ॐ वनस्पतिधूपाय नमः। पादयोपद्यं हस्तयोरर्घ्यं मुखे आत्मनीयं सर्वाङ्गे सुस्नानीयं समर्पयामि। एष गन्धाय मे अक्षिताः इमानि पुष्पाणि समर्पयामि। प्रार्थनापूर्वकं नमस्करोमि। ॐ वासनां वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ श्री गुरुचरणकमलेभ्यो नमः। ॐ कुलानां सुखदा शान्ता सर्वदा कुलवर्धनम् आयुर्बलं दशो देहि कुलदेव नमोऽस्तु ते। ॐ सर्वेभ्यो कुलदेवेभ्यो नमः। प्रतिज्ञाकरणम्। ॐ विष्णु विष्णु विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया वर्तमानस्य अधिश्रीब्राह्मणद्वितीये प्रारार्धे श्रीश्वेतभारागदते भेवस्मन्तरे अष्टाविष्टित्वे युगे कलियुगे कलिप्रथम चरणे भूलोके जम्बुद्वीपे वातवर्षे वातखण्डे आर्यावर्तान्तर्गतदेशे कुमारिकाक्षेत्रे बुद्धवतारे षष्ठे संवत्सराणां मध्ये पिङ्गलनामि संवत्सरे उत्तरायणे गते चन्द्रे दक्षिणायने सूर्ये महामाङ्गल्य प्रथमासनमासोत्वे मासे शान्तऋतोष्ण भाद्रपदमासे कृष्णे पक्षे अद्य अष्टम्यायां शुभपुण्यतिथौ गुरुवारसन्नतानां रोहिणी नक्षत्रमुहूर्तोपेतायां वत्सगोत्रोत्पन्नाः योगीन्द्रशास्त्रीजी महाराजानां रेखानां निष्पत्नीकोऽहम् आत्मना सपुत्रस्य सुशान्त शर्मोऽहं सर्वेषां कल्याणकामण्योऽहं सर्वकल्याणार्थे अद्य कृष्णजन्माष्टम्यायां शुभपुण्यतिथौ भगवन्नारायणो प्रीत्यर्थे अद्य षोडशोपचारपूजन एवं च तुलसीपत्रेण सहस्रार्चनकर्मणा साङ्गतार्थं सर्वेषां कल्याणकामण्योऽहम् अद्य गणपत्यादिपूजनं पञ्चोङ्काराणां गौर्यादिषोडशमातृकानां पूजनं सूर्याद्यावाहितदेवानां पूजनं विशेषत्याः षोडशोपचारलक्ष्मीनारायणोः पूजनं सहस्र अर्चनं होम यज्ञकर्मम् अहं भयं सम्भोज कुर्मः। हरि ओं जाग्रतो दूरमुदे त्रिदेवन्तदुसप्तस्य तदेवेति दूरङ्गमञ्ज्योतिगाञ्ज्योतिरेकान्तन्नमे मनः शिवसङ्कल्पमस्तु। बृहस्ते अक्षरान् पुष्पाणि विद्वान्। हरिः ओं स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। पायाः पृथिव्यां पायोः खलीषु पायो दिव्यान्तरिक्षे पायोदाः पायस्वतीः प्रदिशः सन्तु मयम् विष्णोरराडमसि विष्णोः षणतरीस्थो विष्णोः स्योरसि विष्णोर्द्रवोऽसि वैष्णवसि विष्णवे त्वायग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोक्षदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि विश्वानि देव सवितुर्दुरितानि परासुव यत्पदन्तन्नयासुव इमा रुद्राय तवसि कपिर्दिने खयद्वीराय प्रवरा महीमतीः यथा शमसद्भिपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननाथुरम् एतं ते देव सवितुर्यज्ञं राहुर्बृहस्पतये ब्रह्मणे तेन यज्ञमवतेन यज्ञपतिं तेन मामव मनो ज्योतिर्युगतामायस्य बृहस्पतिर्यमिमां तनो त्वरिष्टं जयगुं समिमं ददातु विश्वे देवास इह मादयन्तामहं प्रतिष्ठ एकपि प्रतिष्ठानामयज्ञो यत्रीतेन जयनेन जयन्तेन सर्वमेव प्रतिष्ठितं भवति। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो ममयाहमजानि गर्वधमा त्वमयासि गर्वधम्। नमो गणेभ्यो गणपतिरस्य वो नमो नमो दातेभ्यो गाधपतिरस्य वो नमो नमो विषेभ्यो घृतस्पतिरस्य वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। अम्बे अम्बिके अम्बालिके नमः नयति कश्चन ससदृशवगाः सुभद्रिकां तां वीरवासिनीम्। ॐ हरिद्विभूतिसहिताय श्रीमन्महागणाधिपतये नमः। ध्यानार्थी पूजनार्थी अक्षरान् पुष्पाणि समर्पयामि। ॐ गजाननं भूतगणानिसेवितं कपिध्वजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। नमो दिव्ये महादिव्ये शिवाये सततं नमः। नमः प्रकृत्ये भद्राये धियताः प्रणताः सन्तान्। ॐ श्रीगणेशम्बिकाभ्यां नमः। पुष्पात्मोपरि निधाय ॐ मृगमोऽस्मि समानानामुभिदामिव सूर्यः इमन्तमवितिष्ठामि यो मा कश्च विदासति। श्रीगणेशम्बिकाभ्यां नमः। पुष्पासनोपरि निधाय क्रमेण पाद्यं समर्पयामि। हरिः ॐ एतावानस्य महिमान्नो याजाञ्जतोरुगाः। पादो सर्वा भूतानि त्रिपादस्यामृतं दिवि। श्रीगणेशम्बिकाभ्यां नमः। पद्यं समर्पयामि अर्घ्यम्। ॐ ददो विराडयाय तद्धिराजो अधिपूरुगाः सजातो अत्यरिजतवशात् भूमिमधो पुरः। ॐ तस्माजैना सर्वभूतः संवृतं निखदायम् अशुस्ताञ्च ग्रीवाभ्यानारण्यागम्याश्च शुद्धजलस्नानम्। ॐ तस्माजैना सर्वभूतः संवृतं निखदायम् पशुस्ताञ्च ग्रीवाभ्यानारण्यागम्याश्च शुद्धजलस्नानं समर्पयामि। एकतन्त्रेण पञ्चामृतस्नानम्। हरिः ॐ पञ्चनद्याः सरस्वतीमभियन्ति सुस्रोतसः सरस्वती तु पञ्चदासोऽधीशी भवत्सरित। ॐ पञ्चामृतं मया नीतं वयोदधिघृतं मधु शर्कराया समायुक्तं स्नानार्थं प्रतिगृह्यताम्। पञ्चामृतस्नानं शुद्धोदकं समर्पयामि। ॐ देवसत्त्वा सविदुः प्रसवे अश्विनोर्वाहुभ्यां भूष्ण हस्ताभ्याम् अङ्गप्रक्षणं समर्पयामि। ॐ शुद्धवादः सर्वशुद्धवादो मणिवादस्त्वाश्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये करणायाम अवतारुद्रा नभोरूपाः पारजन्या। ॐ श्री गणेशम्बिकाभ्यां नमः। अङ्गप्रक्षणं समर्पयामि। ॐ श्री गणेशम्बिकाभ्यां नमः। अङ्गप्रक्षणं समर्पयामि। पुनः पुष्पास्तोपरि निधाय। ॐ वर्गमोऽस्मि समानानां बुद्धिदामिव सूर्यः इमन्तमवितिष्ठामि यो मा कश्च विदासति। श्रीगणेशम्बिकाभ्यां नमः। अङ्गप्रक्षणं समर्पयामि। तदवस्तरम्। ॐ गणपतये नमः। श्रीगणेशाय नमः। लम्बोदराय नमः। विघ्नविनाशनाय नमः। ॐ युवासुवासाः परिवीदयाघातसुश्रियन्मवधिजायमानः तं धीरासः कवय उन्नयन्ति स्वाद्यो मनसा देवयन्तः। श्रीगणेशम्बिकाभ्यां नमः। वस्त्रं समर्पयामि। यज्ञोपवीतं रोपयामि। ॐ रमज्ञानं रथमं पुरस्तादिसीमतः दुर्जोभेनयावः समुदन्यौपमा अस्य दृष्टाः सतस्य जोणीमततश्च विवः। यज्ञोपवीतं ते आत्मनीयं जलं समर्पयामि। उपवस्तरम्। ॐ सुजातो ज्योतिघासः शर्म वरोधव सदस्वावासोऽग्नि विश्वरूपगुं संवयस्व विवावसो। उपवस्तरं समर्पयामि। गन्धः। ॐ त्वां गन्धर्वाय गणस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोषधे सोमो राजा विद्वान् यक्षमादमुच्यत। गन्धं समर्पयामि। अक्षतान् समर्पयामि। ॐ अक्षन्नमेव दत्तावप्रियाय दुःखतस्तोकतसवानवो दुर्गानविष्ठयामति यो यान्विन्द्रते हरिः। अक्षतान् समर्पयामि। पुष्पमालाम्। ॐ गदिः प्रतिमो दब्धं पुष्पपतिः प्रसूवरिः अश्वा इव सरित्परिद्वीरुदः पारविष्णवः। श्रीगणेशम्बिकाभ्यां नमः। पुष्पं पुष्पमालां समर्पयामि। दुर्वाङ्कुरान् समर्पयामि। ॐ काण्डात् काण्डात् परोहन्ते परुगः परुहस्वरे एवानो दुर्वे नदनो सहस्रेण शतेन च दुर्वाङ्कुरान् समर्पयामि। सुगन्धिद्रव्यं समर्पयामि। ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् सुगन्धिद्रव्यं समर्पयामि। तद्धूपं दीपं दर्शयामि। ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुरायण्यः कृतः ओरोदर्शयद्विषः पद्यागुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्रां वायुश्च प्राणश्च मुखादग्निरजायत। धूपं दीपं दर्शयामि। हस्तो प्रक्षालय नैवेद्यम्। ॐ श्री गणेशं नमः। नैवेद्यं निवेदयामि। ॐ नाभ्यायासीदन्तरिक्षगुं शीर्ष्णव्यौः समवर्तत पद्याम्भो दिशः श्रोत्रान् तथा लोकान् अकल्पयन्। नैवेद्यं निवेदयामि। ग्रासमुद्रां प्रदर्शये। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। नैवेद्यान्ते आत्मनीयं जलं समर्पयामि। कदलीफलानि समर्पयामि। ॐ जाः फलिनीर्जा अफला पुष्पाया च पुष्पणेः बृहस्पति प्रसूतास्तानो मुञ्चन्तद्भुं हसः। श्रीगणेशम्बिकाभ्यां नमः। ऋतुफलानि समर्पयामि। मुखवासार्थे ताम्बूलपत्राणि वा। ॐ याः फलिनीर्जा अफला पुष्पाया च पुष्पणीः बृहस्पति प्रसूतास्तानो मुञ्चन्तद्भुं हसः। ॐ यत्पुरुषेणहमिघा देवायुध्यमतन्वद वसन्तोऽस्यासीदायं मेघमैत्मः शरद्भविः। श्रीगणेशम्बिकाभ्यां नमः। ताम्बूलपत्राणि समर्पयामि। द्राक्षाफलं समर्पयामि। सार्वण्यार्थे द्रव्यदक्षिणां समर्पयामि। ॐ हिरण्यगर्भाः समामृतदाग्निभूतस्य यातः पतिरेकयासीत्।